ॐ श्री गुरुभ्यो नमः। हरिः ॐ। ॐ स्वादिष्ठया मदिष्ठया पवस्व सोमधारया इन्द्राय पातवे सुतः रक्षोहा विश्वचर्षणिरभियो निमयो हतं द्रुणा सधस्थमासदत् वरिभो धातमो भवमंहिष्ठो वृत्रहन्तमः पर्षिराधो ओम अभ्यर्षमहानां देवानां वीतिमन्धसा अभिवाजमुतश्रवाः त्वामत्था आचरामसि तदिदर्थं दिवे दिवे इन्दो त्वेन आशसाः पुनातीते परश्रुतं सोमं सूर्यस्य दुहिता वारेण शश्वतातना तमीमन्वीः समर्य गृह्णन्ति योषणो दश स्वसाहारः पार्येः दिवि तमीं हिन्वन्त्यग्रुवो धमन्ति बाकुरन्दृतिं त्रिधातु वारणं मधु अभीममघ्न्याः उत श्रीणन्ति धेनवशिशुं सोममिन्द्राय पातवे अस्येदिन्द्रो मदेष्वा विश्वा वृत्राणि जिघ्नते शूरो मघा च मुंहते पवस्वदेव वीरति पवित्रं सोमरं ह्या इन्द्रमिन्दो वृषावीश आवत्स्यस्वमहिप्सरो वृषेन्दो द्युम्नवत्तमः आयो निन्धर्णसिस्सदः अधुक्षतप्रियं मधुधारा सुतस्य वेधसाः अपोवसिष्ठसुक्रतुः महान्तं त्वामहीरन्वापो अर्षन्ति सिन्धवः यद्गोभिर्वासयिष्यसे समुद्रो अप्सुमामृजे विष्टम्भो धरुणो दिवः सोमः पवित्रे अस्मयुः अचिक्रदद्वृषा हरिर्महान् मित्रो न दर्शतः संसूर्येण रोचते गिरस्त इन्द ओजसा मर्मृज्यन्ते अपस्युवाः या भर्मदाय शुम्भसे तन्त्वामदाय घृष्वाय उलोककृत्नुमीमहे तव प्रशस्तयो महीः अस्मभ्यमिन्दविन्द्रयुर्मध्वः पवस्वधारया पर्जन्यो वृष्टिमाँ इव गोषा इन्दो नृषा अस्य श्वसा वा अजसा उत आत्मा यज्ञस्य पूर्व्यः एष देवो अमर्त्यः पर्णवीरिव दीयति अभिद्रोणान्यासदम् एष देवो विपाकृतो तिह्वरांसि धावति पवमानो अदाहभ्यः एष देवो विपन्युभिः पवमानऋतायुभिः हरिर्वाजाय मृज्यते एष विश्वा अनिवार्या शूरो यन्नीव सत्त्वभिः पवमानस्य शासति एष देवो राथर्यति पवमानो दशस्यति आविष्कृणोति वग्वनुम् एष विप्रैरभिष्टुतोपो देवो विगाहते दधद्रत्नानि दाशुषे एष दिवं विधावति तिरोर्जांसि धारया पवमानः कनिक्रदते। एष दिवं व्यासरत्तिरोरजांस्यस्पृतः पवमानस्वद्भरः एष प्रत्नेन जन्माना देवो देवेभ्यः सुतः हरिः पवित्रे अर्षति। एष उस्य पूर्वव्रतो जज्ञानो जनयन्निशाः धारया पवते सुतः। सना च सोमजेषी च पवमानमहिश्रवाः अथा नो वस्य संस्कृधि सना ज्योतिः सना स्वा अर्विश्वा च सोमसौभगा अथा नो वस्य संस्कृधि सना दक्षमुतक्रतुमप सोममृधोजिहि अथा नो वस्य संस्कृधि पवीतारः पुनीतन सोममिन्द्राय पातवे अथा नो वस्य संस्कृधि। त्वं सूर्येण आभजत वक्रत्वा तभोतिभिः अथा नो वस्य संस्कृधि। तव क्रत्वा तभोतिभर्ज्योक्पश्येम सूर्यम् अथा नो वस्य संस्कृधि। अभ्यर्षस्वायुधसोमद्बिबर्ह संरयिम् अथा नो वस्य संस्कृधि। अभ्या अर्षानपच्युतो रयिं समत्सु सासहिः अथा नो वस्य संस्कृधि। त्वायज्ञैरविवृधन् पवमानविधर्मणि अथा नो वस्य संस्कृधि। रयिन्नश्चित्रमश्विनमिन्दो विश्वायुमाभर अथा नो वस्य संस्कृधि। समिद्धो विश्वतस्पतिः। ॐ।